शिवः प्रचोदयात् स्वाहा रुद्रं वीरं महाविष्णुं जलन्तं सर्वलोकं नृसिंहं भीषणं भद्रं मृत्युर्नमामि अहं स्वाहा नन्दो यत्र धेनामनसा वाचमग्रथा रासधाय सख्याविदाते रुद्रेशा दक्षिणहितादिवाच स्वाहा वक्रनकाय विद्महे तेजदग्रष्टाय देवहे तन्नो विद्मः प्रचोदयात् स्वाहा इष्टदेवता कुलदेवता पंचायतन देवता दहिता नारसिंहस्वामी देवता अनुग्रह प्रसाद फल सिद्धिरस्तु अस्पादकृत्यगाह नक्षत्रं देवमिन्द्रयं इदमासाग्निलक्षणं हरिरासन्दोतना यस्य भाण्डरत्मजो यस्य केतवः यस्येवा विश्वा भवनानि सर्वाः सकर्षिकाभिरविस्वन्वरः अग्नितो देवस्य विदेददात स्वाहा आत्मानं भरणीर्भरन्तो तद्यपो राजा भगवानदिष्टा लोकस्य राजा महतो महान्धे सुगमनःपन्थापयं गृणोतो यस्मिन्नक्षत्रे जमयेति राजाः यस्मिन्नेवमभ्यषिञ्चन्ति देवाः तदस्य चित्रकं हविष